अथ श्रीपञ्चमुखी हनुमत् हृदयस्तोत्रम्। विनियोगः। ॐ अस्य श्रीपञ्चवक्त्र हनुमत् हृदयस्तोत्रस्य भगवान् श्रीरामचन्द्र ऋषिः, अनुष्टुप् छन्दः, श्रीपञ्चवक्त्र हनुमान देवता, ॐ बीजं रुद्रमूर्तये इति शक्तिः, स्वाहा कीलकम्। श्रीपञ्चवक्त्र हनुमद्देवता प्रसाद सिद्ध्यर्थे जपे विनियोगः। ध्यानं। ध्यायेद्बालदिवाकरद्युतिनिभं देवारिदर्पापहं देवेन्द्रप्रमुखः प्रशस्तयशसं देदीप्यमानं ऋचा सुग्रीवादिसमस्तवानरयुतं सुव्यक्ततत्त्वप्रियं संरक्तारुणलोचनं पवनजं पीताम्बरालङ्कृतम् इति ध्यानम्। ॐ नमो वायुपुत्राय पञ्चवक्त्राय ते नमः। नमोऽस्तु दीर्घबालाय राक्षसान्तकराय च वज्रदेह नमस्तुभ्यं शताननमदापः। सीतासन्तोषकरणा नमो राघव किङ्करा सृष्टिप्रवर्तक नमो महास्थित नमो नमः। कलाकाष्ठस्वरूपाय माससंवत्सरात्मका नमस्ते ब्रह्मरूपाय शिवरूपाय ते नमः। नमो विष्णुस्वरूपाय सूर्यरूपाय ते नमः। नमो वह्निस्वरूपाय नमो गगनचारिणे सर्वरम्भावनचर अशोकवननाशका नमो कैलासनिलय मलयाचलसंश्रय नमो रावणनाशाय इन्द्रजिद्वधकारिणे महादेवात्मक नमो नमो वायुतनोद्भव नमः सुग्रीव सचिव सीतासन्तोषकारणा समुद्रोल्लङ्घन नमो सौमित्रेः प्राणदायका महावीर नमस्तुभ्यं दीर्घबाहो नमो नमः। दीर्घबाल नमस्तुभ्यं वज्रदेह नमो नमः। छायाग्रहहर नमो वरसौम्यमुखे क्षणा सर्वदेववसु संसेव्य मुनिसङ्घ नमस्कृता अर्जुनध्वंस संवास कृष्णार्जुन सुपूजिता धर्मार्थकाममोक्षाख्या पुरुषार्थप्रवर्तका ब्रह्मास्त्रबन्द्य भगवन् आहतासुरनायका भक्तकल्पमहाभुज भूतबेतालनाशका दुष्टग्रहहरानन्ता वासुदेव नमोऽस्तु ते। श्रीरामकार्ये चतुरा पार्वती गर्भसम्भवा नमः पम्पावनचरा ऋष्यमोककृतालया धान्यमाली शापहर कालनेमिनिबर्हणा सुवर्चला प्राणनाथ रामचन्द्रपरायणा नमो वर्गस्वरूपाय वर्णनीय गुणोदय वरिष्ठाय नमस्तुभ्यं वेदरूप नमो नमः। नमस्तुभ्यं नमस्तुभ्यं भूयो भूयो नमाम्यहम् इति ते कथितं देवी हृदयं श्रीहनुमतः। सर्वसम्पत्करं पुण्यं सर्वसौख्यविवर्धनं दुष्टभूतग्रहहरं क्षयापस्मारनाशनं यस्त्वात्मनियमो भक्त्या वायुसूनोः सुमङ्गलं हृदयं पठते नित्यं स ब्रह्म सदृशो भवेत्। अजप्तं हृदयं य इमं मन्त्रं जपति मानवः स दुःखं शीघ्रमाप्नोति मन्त्रसिद्धिर्न जायते। सत्यं सत्यं पुनः सत्यं मन्त्रसिद्धिकरं परम्। इत्थं च कथितं पूर्वं साम्बेन स्वप्रियां प्रति महर्षेर्गौतमात् पूर्वं मया प्राप्तमिदं मुने। तन्मया प्रहितं सर्वं शिष्यवात्सल्यकारणात्। ॐ नमो वायुपुत्राय पञ्चवक्त्राय ते नमः। नमोऽस्तु दीर्घबालाय राक्षसान्तकराय च। वज्रदेह नमस्तुभ्यं शताननमदापह। सीतासन्तोषकरण नमो राघव किङ्कर। सृष्टिप्रवर्तक नमो महास्थित नमो नमः। कलाकाष्ठस्वरूपाय माससंवत्सरात्मक नमस्ते ब्रह्मरूपाय शिवरूपाय ते नमः। नमो विष्णुस्वरूपाय सूर्यरूपाय ते नमः। नमो वह्निस्वरूपाय नमो गगनचारिणे। सर्वरम्भावनचर अशोकवननाशक नमो कैलासनिलय मलयाचलसंश्रय। नमो रावणनाशाय इन्द्रजिद्वधकारिणे। महादेवात्मक नमो नमो वायुतनोद्भव। नमः सुग्रीव सचिव सीतासन्तोषकारण। समुद्रोल्लङ्घन नमो सौमित्रेः प्राणदायक। महावीर नमस्तुभ्यं दीर्घबाहो नमो नमः। दीर्घबाल नमस्तुभ्यं वज्रदेह नमो नमः। छायाग्रहहर नमो वरसौम्यमुखे क्षणा। सर्वदेववसुसंसेव्य मुनिसङ्घ नमस्कृत। अर्जुनध्वंससंवास कृष्णार्जुनसुपूजिता। धर्मार्थकाममोक्षाख्य पुरुषार्थप्रवर्तक। ब्रह्मास्त्रबन्द्य भगवन् आहतासुरनायक। भक्तकल्पमहाभुज भूतबेतालनाशक। दुष्टग्रहहरानन्त वासुदेव नमोऽस्तु ते। श्रीरामकार्ये चतुरा पार्वती गर्भसम्भव। नमः पम्पावनचर ऋष्यमोककृतालय। धान्यमाली शापहर कालनेमिनिबर्हण। सुवर्चला प्राणनाथ रामचन्द्रपरायण। नमो वर्गस्वरूपाय वर्णनीय गुणोदय। वरिष्ठाय नमस्तुभ्यं वेदरूप नमो नमः। नमस्तुभ्यं नमस्तुभ्यं भूयो भूयो नमाम्यहम्। इति ते कथितं देवी हृदयं श्रीहनुमतः। सर्वसम्पत्करं पुण्यं सर्वसौख्यविवर्धनं। दुष्टभूतग्रहहरं क्षयापस्मारनाशनं। यस्त्वात्मनियमो भक्त्या वायुसूनोः सुमङ्गलं। हृदयं पठते नित्यं स ब्रह्मसदृशो भवेत्। अजप्तं हृदयं य इमं मन्त्रं जपति मानवः। स दुःखं शीघ्रमाप्नोति मन्त्रसिद्धिर्न जायते। सत्यं सत्यं पुनः सत्यं मन्त्रसिद्धिकरं परम्। इत्थं च कथितं पूर्वं साम्बेन स्वप्रियां प्रति। महर्षेर्गौतमात् पूर्वं मया प्राप्तमिदं मुने। तन्मया प्रहितं सर्वं शिष्यवात्सल्यकारणात्। ॐ नमो वायुपुत्राय पञ्चवक्त्राय ते नमः। नमोऽस्तु दीर्घबालाय राक्षसान्तकराय च। वज्रदेह नमस्तुभ्यं शताननमदापह। सीतासन्तोषकरण नमो राघव किङ्कर। सृष्टिप्रवर्तक नमो महास्थित नमो नमः। कलाकाष्ठस्वरूपाय माससंवत्सरात्मक नमस्ते ब्रह्मरूपाय शिवरूपाय ते नमः। नमो विष्णुस्वरूपाय सूर्यरूपाय ते नमः। नमो वह्निस्वरूपाय नमो गगनचारिणे। सर्वरम्भावनचर अशोकवननाशक नमो कैलासनिलय मलयाचलसंश्रय। नमो रावणनाशाय इन्द्रजिद्वधकारिणे। महादेवात्मक नमो नमो वायुतनोद्भव। नमः सुग्रीव सचिव सीतासन्तोषकारण। समुद्रोल्लङ्घन नमो सौमित्रेः प्राणदायक। महावीर नमस्तुभ्यं दीर्घबाहो नमो नमः। दीर्घबाल नमस्तुभ्यं वज्रदेह नमो नमः। छायाग्रहहर नमो वरसौम्यमुखे क्षणा। सर्वदेव वसु संसेव्य मुनिसंघ नमस्कृता। अर्जुनध्वंस संवास कृष्णार्जुन सुपूजिता। धर्मार्थ काम मोक्षाख्या पुरुषार्थ प्रवर्तका। ब्रह्मास्त्रबन्द्य भगवन् आहतासुरनायका। भक्तकल्पमहाभुज भूतबेतालनाशका। दुष्टग्रहहरानन्ता वासुदेव नमोऽस्तु ते। श्रीरामकार्ये चतुरा पार्वती गर्भसंभवा। नमः पम्पावनचरा ऋष्यमोककृतालया। धान्यमाली शापहर कालनेमिनिबर्हणा। सुवर्चला प्राणनाथ रामचन्द्रपरायणा। नमो वर्गस्वरूपाय वर्णनीय गुणोदय। वरिष्ठाय नमस्तुभ्यं वेदरूप नमो नमः। नमस्तुभ्यं नमस्तुभ्यं भूयो भूयो नमाम्यहम्। इति ते कथितं देवी हृदयं श्रीहनुमतः। सर्वसम्पत्करं पुण्यं सर्वसौख्यविवर्धनं। दुष्टभूतग्रहहरं क्षयापस्मारनाशनं। यस्त्वात्मनियमो भक्त्या वायुसूनोः सुमङ्गलं। हृदयं पठते नित्यं स ब्रह्मसदृशो भवेत्। अजप्तं हृदयं य इमं मन्त्रं जपति मानवः। स दुःखं शीघ्रमाप्नोति मन्त्रसिद्धिर्न जायते। सत्यं सत्यं पुनः सत्यं मन्त्रसिद्धिकरं परम्। इत्थं च कथितं पूर्वं साम्बेन स्वप्रियां प्रति। महर्षेर्गौतमात् पूर्वं मया प्राप्तमिदं मुने। तन्मया प्रहितं सर्वं शिष्यवात्सल्यकारणात्। ॐ नमो वायुपुत्राय पञ्चवक्त्राय ते नमः। नमोऽस्तु दीर्घबालाय राक्षसान्तकराय च। वज्रदेह नमस्तुभ्यं शताननमदापः। सीतासन्तोषकरणा नमो राघव किङ्करा। सृष्टिप्रवर्तक नमो महास्थित नमो नमः। कलाकाष्ठस्वरूपाय माससंवत्सरात्मका। नमस्ते ब्रह्मरूपाय शिवरूपाय ते नमः। नमो विष्णुस्वरूपाय सूर्यरूपाय ते नमः। नमो वह्निस्वरूपाय नमो गगनचारिणे। सर्वरम्भावनचरा अशोकवननाशका। नमो कैलासनिलया मलयाचलसंश्रया। नमो रावणनाशाय इन्द्रजिद्वधकारिणे। महादेवात्मक नमो नमो वायुतनोद्भवा। नमः सुग्रीव सचिवा सीतासन्तोषकारणा। समुद्रोल्लङ्घन नमो सौमित्रेः प्राणदायका। महावीर नमस्तुभ्यं दीर्घबाहो नमो नमः। दीर्घबाल नमस्तुभ्यं वज्रदेह नमो नमः। छायाग्रहहर नमो वरसौम्यमुखे क्षणा। सर्वदेव वसु संसेव्य मुनिसंघ नमस्कृता। अर्जुनध्वंस संवास कृष्णार्जुन सुपूजिता। धर्मार्थ काम मोक्षाख्या पुरुषार्थ प्रवर्तका। ब्रह्मास्त्रबन्द्य भगवन् आहतासुरनायका। भक्तकल्पमहाभुज भूतबेतालनाशका। दुष्टग्रहहरानन्ता वासुदेव नमोऽस्तु ते। श्रीरामकार्ये चतुरा पार्वती गर्भसंभवा। नमः पम्पावनचरा ऋष्यमोककृतालया। धान्यमाली शापहर कालनेमिनिबर्हणा। सुवर्चला प्राणनाथ रामचन्द्रपरायणा। नमो वर्गस्वरूपाय वर्णनीय गुणोदय। वरिष्ठाय नमस्तुभ्यं वेदरूप नमो नमः। नमस्तुभ्यं नमस्तुभ्यं भूयो भूयो नमाम्यहम्। इति ते कथितं देवी हृदयं श्रीहनुमतः। सर्वसम्पत्करं पुण्यं सर्वसौख्यविवर्धनं दुष्टभूतग्रहहरं क्षयापस्मारनाशनं। यस्त्वात्मनियमो भक्त्या वायुसूनोः सुमङ्गलं हृदयं पठते नित्यं स ब्रह्मसदृशो भवेत्। अजप्तं हृदयं य इमं मन्त्रं जपति मानवः स दुःखं शीघ्रमाप्नोति मन्त्रसिद्धिर्न जायते। सत्यं सत्यं पुनः सत्यं मन्त्रसिद्धिकरं परम्। इत्थं च कथितं पूर्वं साम्बेन स्वप्रियां प्रति महर्षेर्गौतमात् पूर्वं मया प्राप्तमिदं मुने। तन्मया प्रहितं सर्वं शिष्यवात्सल्यकारणात्। ॐ नमो वायुपुत्राय पञ्चवक्त्राय ते नमः। नमोऽस्तु दीर्घबालाय राक्षसान्तकराय च। वज्रदेह नमस्तुभ्यं शताननमदापः। सीतासन्तोषकरण नमो राघव किङ्करा। सृष्टिप्रवर्तक नमो महास्थित नमो नमः। कलाकाष्ठस्वरूपाय माससंवत्सरात्मक नमस्ते ब्रह्मरूपाय शिवरूपाय ते नमः। नमो विष्णुस्वरूपाय सूर्यरूपाय ते नमः। नमो वह्निस्वरूपाय नमो गगनचारिणे। सर्वरम्भावनचर अशोकवननाशक नमो कैलासनिलय मलयाचलसंश्रय। नमो रावणनाशाय इन्द्रजिद्वधकारिणे। महादेवात्मक नमो नमो वायुतनोद्भव। नमः सुग्रीव सचिव सीतासन्तोषकारणा। समुद्रोल्लङ्घन नमो सौमित्रेः प्राणदायक। महावीर नमस्तुभ्यं दीर्घबाहो नमो नमः। दीर्घबाल नमस्तुभ्यं वज्रदेह नमो नमः। छायाग्रहहर नमो वरसौम्यमुखे क्षणा। सर्वदेववसुसंसेव्य मुनिसङ्घ नमस्कृता। अर्जुनध्वंस संवास कृष्णार्जुन सुपूजिता। धर्मार्थकाममोक्षाख्या पुरुषार्थप्रवर्तका। ब्रह्मास्त्रबन्द्य भगवन् आहतासुरनायका। भक्तकल्पमहाभुज भूतबेतालनाशका। दुष्टग्रहहरानन्ता वासुदेव नमोऽस्तु ते। श्रीरामकार्ये चतुरा पार्वती गर्भसम्भवा। नमः पम्पावनचरा ऋष्यमोककृतालया। धान्यमाली शापहर कालनेमिनिबर्हणा। सुवर्चला प्राणनाथ रामचन्द्रपरायणा। नमो वर्गस्वरूपाय वर्णनीय गुणोदय। वरिष्ठाय नमस्तुभ्यं वेदरूप नमो नमः। नमस्तुभ्यं नमस्तुभ्यं भूयो भूयो नमाम्यहम्। इति ते कथितं देवी हृदयं श्रीहनुमतः। सर्वसम्पत्करं पुण्यं सर्वसौख्यविवर्धनं दुष्टभूतग्रहहरं क्षयापस्मारनाशनं। यस्त्वात्मनियमो भक्त्या वायुसूनोः सुमङ्गलं हृदयं पठते नित्यं स ब्रह्मसदृशो भवेत्। अजप्तं हृदयं य इमं मन्त्रं जपति मानवः स दुःखं शीघ्रमाप्नोति मन्त्रसिद्धिर्न जायते। सत्यं सत्यं पुनः सत्यं मन्त्रसिद्धिकरं परम्। इत्थं च कथितं पूर्वं साम्बेन स्वप्रियां प्रति महर्षेर्गौतमात् पूर्वं मया प्राप्तमिदं मुने। तन्मया प्रहितं सर्वं शिष्यवात्सल्यकारणात्। ॐ नमो वायुपुत्राय पञ्चवक्त्राय ते नमः। नमोऽस्तु दीर्घबालाय राक्षसान्तकराय च। वज्रदेह नमस्तुभ्यं शताननमदापः। सीता सन्तोषकरण नमो राघव किङ्करा। सृष्टिप्रवर्तक नमो महास्थित नमो नमः। कलाकाष्ठस्वरूपाय माससंवत्सरात्मक नमस्ते ब्रह्मरूपाय शिवरूपाय ते नमः। नमो विष्णुस्वरूपाय सूर्यरूपाय ते नमः। नमो वह्निस्वरूपाय नमो गगनचारिणे। सर्वरम्भावनचर अशोकवननाशक नमो कैलासनिलय मलयाचलसंश्रय। नमो रावणनाशाय इन्द्रजिद्वधकारिणे। महादेवात्मक नमो नमो वायुतनोद्भव। नमः सुग्रीव सचिव सीता सन्तोषकारण। समुद्रोल्लङ्घन नमो सौमित्रेः प्राणदायक। महावीर नमस्तुभ्यं दीर्घबाहो नमो नमः। दीर्घबाल नमस्तुभ्यं वज्रदेह नमो नमः। छायाग्रहहर नमो वरसौम्यमुखे क्षणा। सर्वदेववसुसंसेव्य मुनिसङ्घ नमस्कृता। अर्जुनध्वंस संवास कृष्णार्जुन सुपूजिता। धर्मार्थकाममोक्षाख्या पुरुषार्थप्रवर्तका। ब्रह्मास्त्रबन्द्य भगवन् आहतासुरनायका। भक्तकल्पमहाभुज भूतबेतालनाशका। दुष्टग्रहहरानन्त वासुदेव नमोऽस्तु ते। श्रीरामकार्ये चतुरा पार्वती गर्भसम्भवा। नमः पम्पावनचरा ऋष्यमोककृतालया। धान्यमाली शापहर कालनेमिनिबर्हणा। सुवर्चला प्राणनाथ रामचन्द्रपरायणा। नमो वर्गस्वरूपाय वर्णनीय गुणोदय। वरिष्ठाय नमस्तुभ्यं वेदरूप नमो नमः। नमस्तुभ्यं नमस्तुभ्यं भूयो भूयो नमाम्यहम्। इति ते कथितं देवी हृदयं श्रीहनुमतः। सर्वसम्पत्करं पुण्यं सर्वसौख्यविवर्धनं। दुष्टभूतग्रहहरं क्षयापस्मारनाशनं। यस्त्वात्मनियमो भक्त्या वायुसूनोः सुमङ्गलं। हृदयं पठते नित्यं स ब्रह्मसदृशो भवेत्। अजप्तं हृदयं य इमं मन्त्रं जपति मानवः। स दुःखं शीघ्रमाप्नोति मन्त्रसिद्धिर्न जायते। सत्यं सत्यं पुनः सत्यं मन्त्रसिद्धिकरं परम्। इत्थं च कथितं पूर्वं साम्बेन स्वप्रियां प्रति। महर्षेर्गौतमात् पूर्वं मया प्राप्तमिदं मुने। तन्मया प्रहितं सर्वं शिष्यवात्सल्यकारणात्। ॐ नमो वायुपुत्राय पञ्चवक्त्राय ते नमः। नमोऽस्तु दीर्घबालाय राक्षसान्तकराय च। वज्रदेह नमस्तुभ्यं शताननमदापः। सीता सन्तोषकरणा नमो राघव किङ्करा। सृष्टिप्रवर्तक नमो महास्थित नमो नमः। कलाकाष्ठस्वरूपाय माससंवत्सरात्मक नमस्ते ब्रह्मरूपाय शिवरूपाय ते नमः। नमो विष्णुस्वरूपाय सूर्यरूपाय ते नमः। नमो वह्निस्वरूपाय नमो गगनचारिणे। सर्वरम्भावनचर अशोकवननाशक नमो कैलासनिलय मलयाचलसंश्रय। नमो रावणनाशाय इन्द्रजिद्वधकारिणे। महादेवात्मक नमो नमो वायुतनोद्भव। नमः सुग्रीव सचिव सीता सन्तोषकारणा। समुद्रोल्लङ्घन नमो सौमित्रेः प्राणदायक। महावीर नमस्तुभ्यं दीर्घबाहो नमो नमः। दीर्घबाल नमस्तुभ्यं वज्रदेह नमो नमः। छायाग्रहहर नमो वरसौम्यमुखे क्षणा। सर्वदेव वसु संसेव्य मुनिसंघ नमस्कृता। अर्जुनध्वंस संवास कृष्णार्जुन सुपूजिता। धर्मार्थकाममोक्षाख्या पुरुषार्थ प्रवर्तका। ब्रह्मास्त्रबन्द्य भगवन् आहतासुरनायका। भक्तकल्पमहाभुज भूतबेतालनाशका। दुष्टग्रहहरानन्ता वासुदेव नमोऽस्तु ते। श्रीरामकार्ये चतुरा पार्वती गर्भसम्भवा। नमः पम्पावनचरा ऋष्यमोककृतालया। धान्यमाली शापहर कालनेमिनिबर्हणा। सुवर्चला प्राणनाथ रामचन्द्रपरायणा। नमो वर्गस्वरूपाय वर्णनीय गुणोदय। वरिष्ठाय नमस्तुभ्यं वेदरूप नमो नमः। नमस्तुभ्यं नमस्तुभ्यं भूयो भूयो नमाम्यहम्। इति ते कथितं देवी हृदयं श्रीहनुमतः। सर्वसम्पत्करं पुण्यं सर्वसौख्यविवर्धनं। दुष्टभूतग्रहहरं क्षयापस्मारनाशनं। यस्त्वात्मनियमो भक्त्या वायुसूनोः सुमङ्गलं। हृदयं पठते नित्यं स ब्रह्मसदृशो भवेत्। अजप्तं हृदयं य इमं मन्त्रं जपति मानवः। स दुःखं शीघ्रमाप्नोति मन्त्रसिद्धिर्न जायते। सत्यं सत्यं पुनः सत्यं मन्त्रसिद्धिकरं परम्। इत्थं च कथितं पूर्वं साम्बेन स्वप्रियां प्रति। महर्षेर्गौतमात् पूर्वं मया प्राप्तमिदं मुने। तन्मया प्रहितं सर्वं शिष्यवात्सल्यकारणात्। ॐ नमो वायुपुत्राय पञ्चवक्त्राय ते नमः। नमोऽस्तु दीर्घबालाय राक्षसान्तकराय च। वज्रदेह नमस्तुभ्यं शताननमदापः। सीतासन्तोषकरणा नमो राघव किङ्करा। सृष्टिप्रवर्तक नमो महास्थित नमो नमः। कलाकाष्ठस्वरूपाय माससंवत्सरात्मका। नमस्ते ब्रह्मरूपाय शिवरूपाय ते नमः। नमो विष्णुस्वरूपाय सूर्यरूपाय ते नमः। नमो वह्निस्वरूपाय नमो गगनचारिणे। सर्वरम्भावनचरा अशोकवननाशका। नमो कैलासनिलया मलयाचलसंश्रया। नमो रावणनाशाय इन्द्रजिद्वधकारिणे। महादेवात्मक नमो नमो वायुतनोद्भवा। नमः सुग्रीव सचिवा सीतासन्तोषकारणा। समुद्रोल्लङ्घन नमो सौमित्रेः प्राणदायका। महावीर नमस्तुभ्यं दीर्घबाहो नमो नमः। दीर्घबाल नमस्तुभ्यं वज्रदेह नमो नमः। छायाग्रहहर नमो वरसौम्यमुखे क्षणा। सर्वदेव वसु संसेव्य मुनिसंघ नमस्कृता। अर्जुनध्वंस संवास कृष्णार्जुन सुपूजिता। धर्मार्थकाममोक्षाख्या पुरुषार्थ प्रवर्तका। ब्रह्मास्त्रबन्द्य भगवन् आहतासुरनायका। भक्तकल्पमहाभुज भूतबेतालनाशका। दुष्टग्रहहरानन्ता वासुदेव नमोऽस्तु ते। श्रीरामकार्ये चतुरा पार्वती गर्भसम्भवा। नमः पम्पावनचरा ऋष्यमोककृतालया। धान्यमाली शापहर कालनेमिनिबर्हणा। सुवर्चला प्राणनाथ रामचन्द्रपरायणा। नमो वर्गस्वरूपाय वर्णनीय गुणोदय। वरिष्ठाय नमस्तुभ्यं वेदरूप नमो नमः। नमस्तुभ्यं नमस्तुभ्यं। भूयो भूयो नमाम्यहम्। इति ते कथितं देवी हृदयं श्रीहनुमतः। सर्वसम्पत्करं पुण्यं सर्वसौख्यविवर्धनं दुष्टभूतग्रहहरं क्षयापस्मारनाशनं। यस्त्वात्मनियमो भक्त्या वायुसूनोः सुमङ्गलं हृदयं पठते नित्यं स ब्रह्मसदृशो भवेत्। अजप्तं हृदयं य इमं मन्त्रं जपति मानवः स दुःखं शीघ्रमाप्नोति मन्त्रसिद्धिर्न जायते। सत्यं सत्यं पुनः सत्यं मन्त्रसिद्धिकरं परम्। इत्थं च कथितं पूर्वं साम्बेन स्वप्रियां प्रति महर्षेर्गौतमात् पूर्वं मया प्राप्तमिदं मुने। तन्मया प्रहितं सर्वं शिष्यवात्सल्यकारणात्। ॐ नमो वायुपुत्राय पञ्चवक्त्राय ते नमः। नमोऽस्तु दीर्घबालाय राक्षसान्तकराय च। वज्रदेह नमस्तुभ्यं शताननमदापः। सीतासन्तोषकरण नमो राघव किङ्करा। सृष्टिप्रवर्तक नमो महास्थित नमो नमः। कलाकाष्ठस्वरूपाय माससंवत्सरात्मक नमस्ते ब्रह्मरूपाय शिवरूपाय ते नमः। नमो विष्णुस्वरूपाय सूर्यरूपाय ते नमः। नमो वह्निस्वरूपाय नमो गगनचारिणे। सर्वरम्भावनचर अशोकवननाशक नमो कैलासनिलय मलयाचलसंश्रय। नमो रावणनाशाय इन्द्रजिद्वधकारिणे। महादेवात्मक नमो नमो वायुतनोद्भव। नमः सुग्रीव सचिव सीतासन्तोषकारण। समुद्रोल्लङ्घन नमो सौमित्रेः प्राणदायक। महावीर नमस्तुभ्यं दीर्घबाहो नमो नमः। दीर्घबाल नमस्तुभ्यं वज्रदेह नमो नमः। छायाग्रहहर नमो वरसौम्यमुखे क्षणा। सर्वदेववसुसंसेव्य मुनिसङ्घ नमस्कृता। अर्जुनध्वंससंवास कृष्णार्जुनसुपूजिता। धर्मार्थकाममोक्षाख्या पुरुषार्थप्रवर्तका। ब्रह्मास्त्रबन्द्य भगवन् आहतासुरनायका। भक्तकल्पमहाभुज भूतबेतालनाशका। दुष्टग्रहहरानन्त वासुदेव नमोऽस्तु ते। श्रीरामकार्ये चतुरा पार्वती गर्भसम्भवा। नमः पम्पावनचरा ऋष्यमोककृतालया। धान्यमाली शापहर कालनेमिनिबर्हणा। सुवर्चला प्राणनाथ रामचन्द्रपरायणा। नमो वर्गस्वरूपाय वर्णनीय गुणोदय। वरिष्ठाय नमस्तुभ्यं वेदरूप नमो नमः। नमस्तुभ्यं नमस्तुभ्यं भूयो भूयो नमाम्यहम्। इति ते कथितं देवी हृदयं श्रीहनुमतः। सर्वसम्पत्करं पुण्यं सर्वसौख्यविवर्धनं दुष्टभूतग्रहहरं क्षयापस्मारनाशनं। यस्त्वात्मनियमो भक्त्या वायुसूनोः सुमङ्गलं हृदयं पठते नित्यं स ब्रह्मसदृशो भवेत्। अजप्तं हृदयं य इमं मन्त्रं जपति मानवः स दुःखं शीघ्रमाप्नोति मन्त्रसिद्धिर्न जायते। सत्यं सत्यं पुनः सत्यं मन्त्रसिद्धिकरं परम्। इत्थं च कथितं पूर्वं साम्बेन स्वप्रियां प्रति महर्षेर्गौतमात् पूर्वं मया प्राप्तमिदं मुने। तन्मया प्रहितं सर्वं शिष्यवात्सल्यकारणात्। ॐ नमो वायुपुत्राय पञ्चवक्त्राय ते नमः। नमोऽस्तु दीर्घबालाय राक्षसान्तकराय च। वज्रदेह नमस्तुभ्यं शताननमदापह। सीतासन्तोषकरण नमो राघव किङ्कर। सृष्टिप्रवर्तक नमो महास्थित नमो नमः। कलाकाष्ठस्वरूपाय माससंवत्सरात्मक नमस्ते ब्रह्मरूपाय शिवरूपाय ते नमः। नमो विष्णुस्वरूपाय सूर्यरूपाय ते नमः। नमो वह्निस्वरूपाय नमो गगनचारिणे। सर्वरम्भावनचर अशोकवननाशक नमो कैलासनिलय मलयाचलसंश्रय। नमो रावणनाशाय इन्द्रजिद्वधकारिणे। महादेवात्मक नमो नमो वायुतनोद्भव। नमः सुग्रीव सचिव सीतासन्तोषकारण। समुद्रोल्लङ्घन नमो सौमित्रेः प्राणदायक। महावीर नमस्तुभ्यं दीर्घबाहो नमो नमः। दीर्घबाल नमस्तुभ्यं वज्रदेह नमो नमः। छायाग्रहहर नमो वरसौम्यमुखेक्षणा। सर्वदेववसुसंसेव्य मुनिसङ्घनमस्कृत। अर्जुनध्वंससंवास कृष्णार्जुनसुपूजिता। धर्मार्थकाममोक्षाख्य पुरुषार्थप्रवर्तक। ब्रह्मास्त्रबन्द्य भगवन् आहतासुरनायक। भक्तकल्पमहाभुज भूतबेतालनाशक। दुष्टग्रहहरानन्त वासुदेव नमोऽस्तु ते। श्रीरामकार्ये चतुरा पार्वती गर्भसम्भव। नमः पम्पावनचर ऋष्यमोककृतालय। धान्यमाली शापहर कालनेमिनिबर्हण। सुवर्चला प्राणनाथ रामचन्द्रपरायण। नमो वर्गस्वरूपाय वर्णनीय गुणोदय। वरिष्ठाय नमस्तुभ्यं वेदरूप नमो नमः। नमस्तुभ्यं नमस्तुभ्यं भूयो भूयो नमाम्यहम्। इति ते कथितं देवी हृदयं श्रीहनुमतः। सर्वसम्पत्करं पुण्यं सर्वसौख्यविवर्धनं। दुष्टभूतग्रहहरं क्षयापस्मारनाशनं। यस्त्वात्मनियमो भक्त्या वायुसूनोः सुमङ्गलं। हृदयं पठते नित्यं स ब्रह्मसदृशो भवेत्। अजप्तं हृदयं य इमं मन्त्रं जपति मानवः। स दुःखं शीघ्रमाप्नोति मन्त्रसिद्धिर्न जायते। सत्यं सत्यं पुनः सत्यं मन्त्रसिद्धिकरं परम्। इत्थं च कथितं पूर्वं साम्बेन स्वप्रियां प्रति। महर्षेर्गौतमात् पूर्वं मया प्राप्तमिदं मुने। तन्मया प्रहितं सर्वं शिष्यवात्सल्यकारणात्। ॐ नमो वायुपुत्राय पञ्चवक्त्राय ते नमः। नमोऽस्तु दीर्घबालाय राक्षसान्तकराय च। वज्रदेह नमस्तुभ्यं शताननमदापह। सीतासन्तोषकरण नमो राघव किङ्कर। सृष्टिप्रवर्तक नमो महास्थित नमो नमः। कलाकाष्ठस्वरूपाय माससंवत्सरात्मक नमस्ते ब्रह्मरूपाय शिवरूपाय ते नमः। नमो विष्णुस्वरूपाय सूर्यरूपाय ते नमः। नमो वह्निस्वरूपाय नमो गगनचारिणे। सर्वरम्भावनचर अशोकवननाशक नमो कैलासनिलय मलयाचलसंश्रय। नमो रावणनाशाय इन्द्रजिद्वधकारिणे। महादेवात्मक नमो नमो वायुतनोद्भव। नमः सुग्रीव सचिव सीतासन्तोषकारण। समुद्रोल्लङ्घन नमो सौमित्रेः प्राणदायक। महावीर नमस्तुभ्यं दीर्घबाहो नमो नमः। दीर्घबाल नमस्तुभ्यं वज्रदेह नमो नमः। छायाग्रहहर नमो वरसौम्यमुखे क्षणा। सर्वदेववसुसंसेव्य मुनिसङ्घ नमस्कृता। अर्जुनध्वंस संवास कृष्णार्जुन सुपूजिता। धर्मार्थकाममोक्षाख्या पुरुषार्थप्रवर्तका। ब्रह्मास्त्रबन्द्य भगवन् आहतासुरनायका। भक्तकल्पमहाभुज भूतबेतालनाशका। दुष्टग्रहहरानन्ता वासुदेव नमोऽस्तु ते। श्रीरामकार्ये चतुरा पार्वती गर्भसम्भवा। नमः पम्पावनचरा ऋष्यमोककृतालया। धान्यमाली शापहर कालनेमिनिबर्हणा। सुवर्चला प्राणनाथ रामचन्द्रपरायणा। नमो वर्गस्वरूपाय वर्णनीय गुणोदय। वरिष्ठाय नमस्तुभ्यं वेदरूप नमो नमः। नमस्तुभ्यं नमस्तुभ्यं भूयो भूयो नमाम्यहम्। इति ते कथितं देवी हृदयं श्रीहनुमतः। सर्वसम्पत्करं पुण्यं सर्वसौख्यविवर्धनं। दुष्टभूतग्रहहरं क्षयापस्मारनाशनं। यस्त्वात्मनियमो भक्त्या वायुसूनोः सुमङ्गलं। हृदयं पठते नित्यं स ब्रह्मसदृशो भवेत्। अजप्तं हृदयं य इमं मन्त्रं जपति मानवः। स दुःखं शीघ्रमाप्नोति मन्त्रसिद्धिर्न जायते। सत्यं सत्यं पुनः सत्यं मन्त्रसिद्धिकरं परम्। इत्थं च कथितं पूर्वं साम्बेन स्वप्रियां प्रति। महर्षेर्गौतमात् पूर्वं मया प्राप्तमिदं मुने। तन्मया प्रहितं सर्वं शिष्यवात्सल्यकारणात्। श्रीपराशरसंहितान्तर्गते श्रीपराशरमैत्रेयसंवादे श्रीपञ्चमुखी हनुमत् हृदयस्तोत्रम्। अथ श्रीकालभैरवाष्टकम्। देवराजसेव्यमानपावनाङ्घ्रिपङ्कजं व्यालयज्ञसूत्रमिन्दुशेखरं कृपाकरं। नारदादियोगिवृन्दवन्दितं दिगम्बरं काशिकापुराधिनाथ कालभैरवं भजे। भानुकोटिभास्वरं भवाब्धितारकं परं नीलकण्ठमीप्सितार्थदायकं त्रिलोचनं। कालकालमम्बुजाक्षमक्षशूलमक्षरं काशिकापुराधिनाथ कालभैरवं भजे। शूलटङ्कपाशदण्डपाणिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयं। भीमविक्रमं प्रभुं विचित्रताण्डवप्रियं काशिकापुराधिनाथ कालभैरवं भजे। भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं स्थितं समस्तलोकविग्रहं। विनिकवणन्मनोज्ञहेमकिङ्किणीलसत्कटिं काशिकापुराधिनाथ कालभैरवं भजे। धर्मसेतुपालकं त्वधर्ममार्गनाशकं कर्मपाशमोचकं सुशर्मदायकं विभुं। स्वर्णवर्णशेषपाशशोभिताङ्गमण्डलं काशिकापुराधिनाथ कालभैरवं भजे। रत्नपादुकाप्रभाभिरामपादयुग्मकं नित्यमद्वितीयमिष्टदैवतं निरञ्जनं। मृत्युदर्पनाशनं करालदंष्ट्रमोक्षणं काशिकापुराधिनाथ कालभैरवं भजे। अट्टहासभिन्नपद्मजाण्डकोशसन्ततिं दृष्टिपातनष्टपापजालमुग्रशासनम्। अष्टसिद्धिदायकं कपालमालिकन्धरं काशिकापुराधिनाथ कालभैरवं भजे। भूतसङ्घनायकं विशालकीर्तिदायकं काशीवासलोकपुण्यपापशोधकं विभुं। नीतिमार्गकोविदं पुरातनं जगत्पतिं काशिकापुराधिनाथ कालभैरवं भजे। कालभैरवाष्टकं पठन्ति ये मनोहरं ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनं शोकमोहदैन्यलोभकोपतापनाशनं ते प्रयान्ति कालभैरवाङ्घ्रिसन्निधिं ध्रुवं। देवराजसेव्यमानपावनाङ्घ्रिपङ्कजं व्यालयज्ञसूत्रमिन्दुशेखरं कृपाकरं नारदादियोगिवृन्दवन्दितं दिगम्बरं काशिकापुराधिनाथ कालभैरवं भजे। भानुकोटिभास्वरं भवाब्धितारकं परं नीलकण्ठमीप्सितार्थदायकं त्रिलोचनं कालकालमम्बुजाक्षमक्षशूलमक्षरं काशिकापुराधिनाथ कालभैरवं भजे। शूलटङ्कपाशदण्डपाणिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयं भीमविक्रमं प्रभुं विचित्रताण्डवप्रियं काशिकापुराधिनाथ कालभैरवं भजे। भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं स्थितं समस्तलोकविग्रहं विनिकवणन्मनोज्ञहेमकिङ्किणीलसत्कटिं काशिकापुराधिनाथ कालभैरवं भजे। धर्मसेतुपालकं त्वधर्ममार्गनाशकं कर्मपाशमोचकं सुशर्मदायकं विभुं स्वर्णवर्णशेषपाशशोभिताङ्गमण्डलं काशिकापुराधिनाथ कालभैरवं भजे। रत्नपादुकाप्रभाभिरामपादयुग्मकं नित्यमद्वितीयमिष्टदैवतं निरञ्जनं मृत्युदर्पनाशनं करालदंष्ट्रमोक्षणं काशिकापुराधिनाथ कालभैरवं भजे। अट्टहासभिन्नपद्मजाण्डकोशसन्ततिं दृष्टिपातनष्टपापजालमुग्रशासनम् अष्टसिद्धिदायकं कपालमालिकन्धरं काशिकापुराधिनाथ कालभैरवं भजे। भूतसङ्घनायकं विशालकीर्तिदायकं काशीवासलोकपुण्यपापशोधकं विभुं नीतिमार्गकोविदं पुरातनं जगत्पतिं काशिकापुराधिनाथ कालभैरवं भजे। कालभैरवाष्टकं पठन्ति ये मनोहरं ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनं शोकमोहदैन्यलोभकोपतापनाशनं ते प्रयान्ति कालभैरवाङ्घ्रिसन्निधिं ध्रुवं। देवराजसेव्यमानपावनाङ्घ्रिपङ्कजं व्यालयज्ञसूत्रमिन्दुशेखरं कृपाकरं नारदादियोगिवृन्दवन्दितं दिगम्बरं काशिकापुराधिनाथ कालभैरवं भजे। भानुकोटिभास्वरं भवाब्धितारकं परं नीलकण्ठमीप्सितार्थदायकं त्रिलोचनं कालकालमम्बुजाक्षमक्षशूलमक्षरं काशिकापुराधिनाथ कालभैरवं भजे। शूलटङ्कपाशदण्डपाणिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयं भीमविक्रमं प्रभुं विचित्रताण्डवप्रियं काशिकापुराधिनाथ कालभैरवं भजे। भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं स्थितं समस्तलोकविग्रहं विनिकवणन्मनोज्ञहेमकिङ्किणीलसत्कटिं काशिकापुराधिनाथ कालभैरवं भजे। धर्मसेतुपालकं त्वधर्ममार्गनाशकं कर्मपाशमोचकं सुशर्मदायकं विभुं स्वर्णवर्णशेषपाशशोभिताङ्गमण्डलं काशिकापुराधिनाथ कालभैरवं भजे। रत्नपादुकाप्रभाभिरामपादयुग्मकं नित्यमद्वितीयमिष्टदैवतं निरञ्जनं। मृत्युदर्पनाशनं करालदंष्ट्रमोक्षणं काशिकापुराधिनाथ कालभैरवं भजे। अट्टहासभिन्नपद्मजाण्डकोशसन्ततिं दृष्टिपातनष्टपापजालमुग्रशासनम्। अष्टसिद्धिदायकं कपालमालिकन्धरं काशिकापुराधिनाथ कालभैरवं भजे। भूतसङ्घनायकं विशालकीर्तिदायकं काशीवासलोकपुण्यपापशोधकं विभुं। नीतिमार्गकोविदं पुरातनं जगत्पतिं काशिकापुराधिनाथ कालभैरवं भजे। कालभैरवाष्टकं पठन्ति ये मनोहरं ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनं। शोकमोहदैन्यलोभकोपतापनाशनं ते प्रयान्ति कालभैरवाङ्घ्रिसन्निधिं ध्रुवं। देवराजसेव्यमानपावनाङ्घ्रिपङ्कजं व्यालयज्ञसूत्रमिन्दुशेखरं कृपाकरं। नारदादियोगिवृन्दवन्दितं दिगम्बरं काशिकापुराधिनाथ कालभैरवं भजे। भानुकोटिभास्वरं भवाब्धितारकं परं नीलकण्ठमीप्सितार्थदायकं त्रिलोचनं। कालकालमम्बुजाक्षमक्षशूलमक्षरं काशिकापुराधिनाथ कालभैरवं भजे। शूलटङ्कपाशदण्डपाणिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयं। भीमविक्रमं प्रभुं विचित्रताण्डवप्रियं काशिकापुराधिनाथ कालभैरवं भजे। भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं स्थितं समस्तलोकविग्रहं। विनिकवणन्मनोज्ञहेमकिङ्किणीलसत्कटिं काशिकापुराधिनाथ कालभैरवं भजे। धर्मसेतुपालकं त्वधर्ममार्गनाशकं कर्मपाशमोचकं सुशर्मदायकं विभुं। स्वर्णवर्णशेषपाशशोभिताङ्गमण्डलं काशिकापुराधिनाथ कालभैरवं भजे। रत्नपादुकाप्रभाभिरामपादयुग्मकं नित्यमद्वितीयमिष्टदैवतं निरञ्जनं। मृत्युदर्पनाशनं करालदंष्ट्रमोक्षणं काशिकापुराधिनाथ कालभैरवं भजे। अट्टहासभिन्नपद्मजाण्डकोशसन्ततिं दृष्टिपातनष्टपापजालमुग्रशासनम्। अष्टसिद्धिदायकं कपालमालिकन्धरं काशिकापुराधिनाथ कालभैरवं भजे। भूतसङ्घनायकं विशालकीर्तिदायकं काशीवासलोकपुण्यपापशोधकं विभुं। नीतिमार्गकोविदं पुरातनं जगत्पतिं काशिकापुराधिनाथ कालभैरवं भजे। कालभैरवाष्टकं पठन्ति ये मनोहरं ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनं। शोकमोहदैन्यलोभकोपतापनाशनं ते प्रयान्ति कालभैरवाङ्घ्रिसन्निधिं ध्रुवं। देवराजसेव्यमानपावनाङ्घ्रिपङ्कजं व्यालयज्ञसूत्रमिन्दुशेखरं कृपाकरं। नारदादियोगिवृन्दवन्दितं दिगम्बरं काशिकापुराधिनाथ कालभैरवं भजे। भानुकोटिभास्वरं भवाब्धितारकं परं नीलकण्ठमीप्सितार्थदायकं त्रिलोचनं। कालकालमम्बुजाक्षमक्षशूलमक्षरं काशिकापुराधिनाथ कालभैरवं भजे। शूलटङ्कपाशदण्डपाणिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयं भीमविक्रमं प्रभुं विचित्रताण्डवप्रियं काशिकापुराधिनाथ कालभैरवं भजे। भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं स्थितं समस्तलोकविग्रहं विनिकवणन्मनोज्ञहेमकिङ्किणीलसत्कटिं काशिकापुराधिनाथ कालभैरवं भजे। धर्मसेतुपालकं त्वधर्ममार्गनाशकं कर्मपाशमोचकं सुशर्मदायकं विभुं स्वर्णवर्णशेषपाशशोभिताङ्गमण्डलं काशिकापुराधिनाथ कालभैरवं भजे। रत्नपादुकाप्रभाभिरामपादयुग्मकं नित्यमद्वितीयमिष्टदैवतं निरञ्जनं मृत्युदर्पनाशनं करालदंष्ट्रमोक्षणं काशिकापुराधिनाथ कालभैरवं भजे। अट्टहासभिन्नपद्मजाण्डकोशसन्ततिं दृष्टिपातनष्टपापजालमुग्रशासनम् अष्टसिद्धिदायकं कपालमालिकन्धरं काशिकापुराधिनाथ कालभैरवं भजे। भूतसङ्घनायकं विशालकीर्तिदायकं काशीवासलोकपुण्यपापशोधकं विभुं नीतिमार्गकोविदं पुरातनं जगत्पतिं काशिकापुराधिनाथ कालभैरवं भजे। कालभैरवाष्टकं पठन्ति ये मनोहरं ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनं शोकमोहदैन्यलोभकोपतापनाशनं ते प्रयान्ति कालभैरवाङ्घ्रिसन्निधिं ध्रुवं। देवराजसेव्यमानपावनाङ्घ्रिपङ्कजं व्यालयज्ञसूत्रमिन्दुशेखरं कृपाकरं नारदादियोगिवृन्दवन्दितं दिगम्बरं काशिकापुराधिनाथ कालभैरवं भजे। भानुकोटिभास्वरं भवाब्धितारकं परं नीलकण्ठमीप्सितार्थदायकं त्रिलोचनं कालकालमम्बुजाक्षमक्षशूलमक्षरं काशिकापुराधिनाथ कालभैरवं भजे। शूलटङ्कपाशदण्डपाणिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयं भीमविक्रमं प्रभुं विचित्रताण्डवप्रियं काशिकापुराधिनाथ कालभैरवं भजे। भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं स्थितं समस्तलोकविग्रहं विनिकवणन्मनोज्ञहेमकिङ्किणीलसत्कटिं काशिकापुराधिनाथ कालभैरवं भजे। धर्मसेतुपालकं त्वधर्ममार्गनाशकं कर्मपाशमोचकं सुशर्मदायकं विभुं स्वर्णवर्णशेषपाशशोभिताङ्गमण्डलं काशिकापुराधिनाथ कालभैरवं भजे। रत्नपादुकाप्रभाभिरामपादयुग्मकं नित्यमद्वितीयमिष्टदैवतं निरञ्जनं मृत्युदर्पनाशनं करालदंष्ट्रमोक्षणं काशिकापुराधिनाथ कालभैरवं भजे। अट्टहासभिन्नपद्मजाण्डकोशसन्ततिं दृष्टिपातनष्टपापजालमुग्रशासनम् अष्टसिद्धिदायकं कपालमालिकन्धरं काशिकापुराधिनाथ कालभैरवं भजे। भूतसङ्घनायकं विशालकीर्तिदायकं काशीवासलोकपुण्यपापशोधकं विभुं नीतिमार्गकोविदं पुरातनं जगत्पतिं काशिकापुराधिनाथ कालभैरवं भजे। कालभैरवाष्टकं पठन्ति ये मनोहरं। ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनं शोकमोहदैन्यलोभकोपतापनाशनं ते प्रयान्ति कालभैरवाङ्घ्रिसन्निधिं ध्रुवं देवराजसेव्यमानपावनाङ्घ्रिपङ्कजं व्यालयज्ञसूत्रमिन्दुशेखरं कृपाकरं नारदादियोगिवृन्दवन्दितं दिगम्बरं काशिकापुराधिनाथ कालभैरवं भजे। भानुकोटिभास्वरं भवाब्धितारकं परं नीलकण्ठमीप्सितार्थदायकं त्रिलोचनं कालकालमम्बुजाक्षमक्षशूलमक्षरं काशिकापुराधिनाथ कालभैरवं भजे। शूलटङ्कपाशदण्डपाणिमादिकारणं श्यामकायमादिदेवमक्षरं निरामयं भीमविक्रमं प्रभुं विचित्रताण्डवप्रियं काशिकापुराधिनाथ कालभैरवं भजे। भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं स्थितं समस्तलोकविग्रहं विनिक्वणन्मनोज्ञहेमकिङ्किणीलसत्कटिं काशिकापुराधिनाथ कालभैरवं भजे। धर्मसेतुपालकं त्वधर्ममार्गनाशकं कर्मपाशमोचकं सुशर्मदायकं विभुं स्वर्णवर्णशेषपाशशोभिताङ्गमण्डलं काशिकापुराधिनाथ कालभैरवं भजे। रत्नपादुकाप्रभाभिरामपादयुग्मकं नित्यमद्वितीयमिष्टदैवतं निरञ्जनं मृत्युदर्पनाशनं करालदंष्ट्रमोक्षणं काशिकापुराधिनाथ कालभैरवं भजे। अट्टहासभिन्नपद्मजाण्डकोशसन्ततिं दृष्टिपातनष्टपापजालमुग्रशासनं अष्टसिद्धिदायकं कपालमालिकन्धरं काशिकापुराधिनाथ कालभैरवं भजे। भूतसङ्घनायकं विशालकीर्तिदायकं काशीवासलोकपुण्यपापशोधकं विभुं नीतिमार्गकोविदं पुरातनं जगत्पतिं काशिकापुराधिनाथ कालभैरवं भजे। कालभैरवाष्टकं पठन्ति ये मनोहरं ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनं शोकमोहदैन्यलोभकोपतापनाशनं ते प्रयान्ति कालभैरवाङ्घ्रिसन्निधिं ध्रुवं। श्रीमच्छङ्कराचार्यविरचितं कालभैरवाष्टकम्।